सर्वेभ्यो नमस्काराः, सादर नमस्ते। गुरुजी नमो नमः। नमो नमः महोदय। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपद्यते जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। अद्य 15 अगस्त इत्युक्ते 15 अगस्त अस्ति। ते सर्वे आगतवन्तः, अतः सर्वेषां धन्यवादाः। उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तरीय संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन संस्कृत सप्ताह प्रत्याधारित प्रेरणा सत्रं समाचर्यते। सर्वविदितमेव अस्मद् ऋषि परंपरा यत् कस्यचिदपि कार्यक्रमस्य शुभारंभे तावत् आदौ मंगलाचरणं भवति। तामेव परंपराम् अनुसरन् अहं वैदिक मंगलाचरणार्थं श्रीवर्धन महोदयम् आह्वयामि। श्रीवर्धन महोदयः वैदिक मंगलाचरणं कृत्वा कार्यक्रमस्य शुभारंभं कारयतु इति। श्रीवर्धनः। महोदय ध्वनिः न आयाति, भवतः म्यूट् अस्ति। श्रीवर्धन महोदयः। हाँ वदतु, अधुना सम्यक्। सर्वेभ्यो नमो नमः। अहं श्रीवर्धन हैगुडे अस्मि। अहं वैदिक मंगलाचरणं करोमि। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्र्यवतु। ॐ यो नो अग्ने अररिवाम् अघायुररातीवामर्चयति द्वयेन मन्त्रो गुरुः पुनरस्तु सो अस्मा अनुमृक्षीष्टतन्वन्दुरुक्तैः। हरिः ओम्। धन्यवादः महोदयः। भवान् अति उत्तम स्वरेण गणपति वंदना कृतवान्, अतः पुनरेकवारं धन्यवादः। गणपति वंदना पश्चात् सरस्वती वंदना भवति, अतः सरस्वती वंदनायै अहम् अलका देवतर्से महोदयम् आकारयामि। अलका देवतर्से महोदय, भवती सरस्वती वंदनया कार्यक्रमस्य शुभारम्भं कारयतु इति। नमो नमः सर्वेभ्यः। मम नाम अलका देवतर्से। अहं महाराष्ट्रराज्ये मुम्बईनगरे निवसामि। गणतन्त्रदिवसस्य कृते सर्वेभ्यः शुभाशया, बहवः शुभाशया। अहं सरस्वतीवन्दनां सादरं करोमि। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापूर्णचन्द्रमौळीं
पुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां विद्याप्रदां शारदाम्। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः भगिनी। भवती अति उत्तमरीत्या समधुरवाण्या अस्माकं वाग्देवतायाः वन्दना कृत्वा कार्यक्रमस्य शुभारम्भ कृतवत्यै भगिन्यै पुनः धन्यवादः। अस्मिन् एव क्रमे यथा नियमः संस्थानगीतिका भवति, अतः संस्थानगीतिकायै अहं पूनम सिंहः महोदयम् आह्वयामि। पूनम सिंह महोदय, भवती संस्थानगीतिका करोतु इति। अस्तु महोदय। सर्वेभ्यो नमो नमः। मम नाम पूनम सिंह अस्ति। अहम् उत्तरप्रदेश संस्थानगीतयः गायामि। श्रुतिसार भार विचार हारं ग्राहयति प्रतिपलमलं निज संस्कृतिं जनमोहिनी संवर्धयत् कविकुलकलम् ऋषि मुनि महापुरुषादिभूषित संस्कृतं जनयुत श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं वसुधादिकविकमनीय रचना सारकङ्गुडिमन्दिरं भवभूति पञ्चमवेद भारत भाव भावन चन्दिरं कवि कालिदास कला कलापन दर्शयत कवि संस्कृतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं प्राकृतकवित्वविकासकं मृदुपालिकाव्यविभावकं पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मलीनमलौकिकं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं योगप्रयोगपुरोहितादि सुराष्ट्रवैभवरक्षकं नेत्रान्मीलितचक्षुषां द्रुतमेव नेत्रविमोचकं साहित्यदर्शनमूलभित्ति नवीनगुणकविशोधकं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं। धन्यवाद। सर्वेभ्यो नमो नमः। धन्यवादः भगिनी। ये विद्या वसुभूषिताः सुकुलजा नीतौ रताः सर्वदा ये नूनं निजकीर्तिरश्मि विभवैर्दिक्षुः प्रकाशाङ्गताः तेषां चापि महात्मना कृतधियां
दासी परा दुर्लभा चेत्कन्या समवाप्यते किमे परम ढाता प्रसन्नः स्वयं ढाता प्रसन्नः स्वयं। अस्मिन् एव क्रमे अतिथि देवो भव इति शास्त्रकथनम् अनुपालयन् समागतस्य अतिथेः वाक्पुष्पैः आतिथ्यं कर्तुं स्वागतगीताय विदुषी अग्रवाल महोदयां निवेदयामि। विदुषी अग्रवाल महोदया स्वागतगीतेन महोदयस्य स्वागतं करोतु इति। विदुषी अग्रवाल। नमो नमः सर्वेभ्यो। मम नाम विदुषी, अहं मुम्बै नगरे निवसामि। अद्य स्वागतगीतेन मुख्य अतिथिना सह अस्मिन् मञ्चे उपस्थिताः सर्वेषां स्वागतम् अहं करोमि। समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमास्व मे। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। प्रणतिभावैर्व्यावरामः स्वागतं शुभवन्दनम्। प्रणतिभावैर्व्यावरामः स्वागतं शुभवन्दनम्। शब्दपुष्पैराचरामः शब्दपुष्पैराचराम श्रीमतामभिनन्दनम्। प्रणतिभावैर्व्यावराम स्वागतं शुभवन्दनम्। प्रणतिभावैर्व्यावरामः स्वागतं शुभवन्दनम्। अतिथिदेव वयं हृदयं सभाजन्पात्रं विधाय। अतिथिदेव वयं हृदयं सभाजन्पात्रं विधाय। प्रीतिकुङ्कुमाक्षतैर्भावैः समं तस्मिन् निधाय। प्रीतिकुङ्कुमाक्षतैर्भावैः समं तस्मिन् निधाय। नयनदीपै वयं कुर्मो नयनदीपै वयं कुर्मो मतिमतां नीराजनम्। नयनदीपै वयं कुर्मो मतिमतां नीराजनम्। प्रणतिभावैर्व्यावरामः स्वागतं शुभवन्दनम्। प्रणतिभावैर्व्यावरामः स्वागतं शुभवन्दनम्। स्वागतं शुभवन्दनम्। स्वागतं शुभवन्दनम्। धन्यवादः सर्वेभ्यो। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। हंस त्वं सुरसुन्दरी गति गुरुर्गङ्गा तरङ्गावलीं निर्धौताङ्घ्रिपरापारमान सर्वसी विहङ्गाधिपः। न च क्षीरं न मौक्तिकं न च वसुधा नाम्भरसुजातं क्वचित् चैकेनाञ्जलिना कथं कथमहो कुर्यां सपर्यां तव कुर्यां सपर्यां तव। अस्मिन् एव क्रमे परिचयाय वाचिकम् अभिनन्दनं वृत्तिकथनाय कर्तुं च संस्थानस्य प्रशिक्षका श्रीमती अनीता वर्मा महोदयां निवेदयामि। कृपया महोदया अतिथ्याः परिचयं कारयतु इति। वन्दे संस्कृत मातरम्। ध्वनिः श्रूयते? आं महोदय, सम्यक् श्रूयते। शरदेन्दु सुन्दर रुचिः चेति सा मे गिरां देवी अपहृत्य तमः सततम् अर्थान् अखिलान् प्रकाशयतु। मृदपि च चन्दनमस्मिन् देशे ग्रामो ग्रामः सिद्ध्यवनं
यत्र च बाला देवी स्वरूपा बालः सर्वे श्रीरामः बालः सर्वे श्रीरामः। भाषा विभाग उत्तर प्रदेश शासनाधीन स्वायत्त शासी संस्था उत्तर प्रदेश संस्कृत संस्थान द्वारा संचालिते सद्यस्य संस्कृत भाषा शिक्षण कक्षान्तर्गते संस्कृत सप्ताहं प्रत्याधारिते अस्मिन् प्रेरणासत्रे भवतां सर्वेषां संस्कृत समुपासकानाम् अनुरागिणानां च हार्दं स्वागतम् अभिनन्दनं च विहरामि। अयं दिवसः सर्वेषां भारतीयानां कृते महत्त्वं बिभर्ति, यतोहि यद्य अद्य अस्माकं स्वतन्त्रता दिवसोऽपि वर्तते। अतः अहम् अनीता वर्मा भवद्भ्यः सर्वेभ्यः स्वतन्त्रता दिवसस्य शुभाशयान् समर्पयामि। अयं संस्कृत सप्ताहोऽपि संस्कृत सप्ताहरूपेण समग्र भारते आयोज्यते। संस्कृतज्ञैः भारत सर्वकारेण नवसहस्रनवशततमे वर्षे संस्कृत दिवसरूपेण घोषितम्। तदारभ्य श्रावणी पूर्णिमायां तिथौ प्रत्येकस्मिन् वर्षे दिवस इदं संस्कृत दिवसरूपेण मन्यते। संस्कृतज्ञैः दिवस इदं संस्कृत सप्ताहरूपेण अपि आयोज्यन्ते। एतदर्थम् अयं प्रेरणासत्रं विशेषं महत्त्वं भज्यते। साम्प्रतम् अस्मिन् प्रेरणासत्रे अस्माकम् उत्साहवर्धनाय संस्कृतभारत्याः कार्यकर्त्री परम विदुषी अहर्निशं संस्कृतसेवामहे इत्यघोषं निधाय समग्रजीवनं संस्कृताय समर्पितवती भगिनी श्रीमती पूनम मालवीया स्व उपस्थितना अमुम प्रेरणासत्रे धन्यं कृतवती। अयम् एतासां महोदयानां परिचयं कारयितुं गौरवम् अनुभवामि। एषा महोदया गतेभ्यः 25 वर्षेभ्यः संस्कृतसेवां कुर्वन्ती अस्ति। संस्कृतस्य उत्थानाय कार्ययोजनाय एतासां महद् योगदानं वर्तते। विश्वविद्यालय अनुदान आयोग द्वारा एवंच राष्ट्रीय संस्कृत संस्थान नवदेहली द्वारा संचालितस्य संस्कृत भाषा शिक्षण केन्द्रस्य प्रशिक्षिकारूपेण अनेकानि केन्द्राणि सञ्चालितवती। इतोपि संस्कृतभारत्याः पक्षतः अनेकानि सम्भाषणशिबिराणि सञ्चालितवती। सम्प्रति इयं द एलिट् आङ्ग्लविद्यालये संस्कृतशिक्षिकारूपेण अपि अध्यापनं कुर्वती अस्ति। अस्मिन् प्रेरणासत्रे अस्याः महोदयायाः स्वागतम् अभिनन्दनं च वर्तते। संस्थानेन सञ्चालितायाः समग्र संभाषण योजनायाः यः परिवेक्षकं करोति तादृश योजना सर्वेक्षकस्य श्रीमान भगवान सिंह चौहान महोदयस्य हार्दं स्वागतम् अभिनन्दनं करोमि।
समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखानां सुधीष्ट कुमार मिश्र महाभागानाम् अपि हार्दं स्वागतम् अभिनन्दनं च करोमि। योजना समन्वयकः श्री धीरज मैथाणी महोदयः, श्रीमान दिव्यरंजनः, सुश्री राधा शर्मा इति एतेषां हार्दं स्वागतम् अभिनन्दनं च करोमि। सत्र संचालने सहकृतवन्तोः महेंद्र मिश्र, विष्णु पाठक, अनीता पांडे, लक्ष्मी नारायण पाठकश्च इत्यन्योः हार्दं स्वागतम् अभिनन्दनं च करोमि। कार्यक्रमे मंगलाचरण, गीतिका, प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं ये करिष्यन्ति तेषां शिक्षार्थिनाम् अन्याः सामाजिकानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। संस्थानस्य वृत्तकथनम्। संस्कृतभाषायाः महत्त्वम्। संस्कृतभाषायाः महत्त्वं न केवलं भारतीयैरेव अपि पाश्चात्यैरपि अङ्गीक्रियते। विश्वस्य प्राचीनतमायाः संस्कृते सभ्यतायाश्च अवगमनाय संस्कृतमेवैकं साधनं वर्तते। संस्कृताध्ययनस्य प्रयोजनानि विचिन्त्यन्ते तर्हि सुकरम् एतत् वक्तुं यत् संस्कृतभाषैव अध्यात्मज्योतिप्रदः आचार्यशास्त्रशिक्षिका जीवनोन्नतिकारिणी। तदर्थ संस्कृतस्य प्रचार प्रसाराय उत्तरप्रदेश संस्कृत संस्थानं स्थापना दिसम्बर मासस्य 31 दिनाङ्के 1879 वर्षे अभवत्। तदारभ्य संस्थानं संस्कृतस्य प्रचार प्रसारार्थं बहुविधानि कार्याणि करोति। यथा संस्थानेन ज्योतिषप्रशिक्षणं, योगप्रशिक्षणं, पौरोहित्यप्रशिक्षणं च सञ्चाल्यते। ये सिविल सेवा परीक्षायां संस्कृतं वैकल्पिकरूपेण स्वीकुर्वन्ति तेषां कृते निःशुल्क कोचिंग अत्र दीयते। संस्कृत नाट्य प्रशिक्षणम् अपि प्रचलति। विविध पुस्तकानां पत्रिकाणां च प्रकाशमपि संस्थानेन क्रियते। एतेषु सर्वेषु च निःशुल्क संस्कृत सम्भाषणं कक्षा अपि संस्थानेन एव सञ्चाल्यते, यत्र विभिन्नेभ्यः स्थानेभ्यः पञ्जीकृतछात्राः पठितुम् आगच्छन्ति। अस्मिन् मासे प्रायशः प्रथम-द्वितीयस्तरीयकक्षाः सन्ति, यत्र प्रायः 200 छात्राः पठन्ति। शिक्षकाश्च तान् पाठयन्ति। एवं अन्ये अपि सह सम्पर्कं स्थापयित्वा एतासु सर्वासु योजनासु संस्कृतसम्भाषणयोजनायां च प्रतिभागं कर्तुं शक्नुवन्ति। अतः अस्माभिः मिलित्वा संस्कृतस्य प्रचारः प्रसारः करणीयः। एतादृशाः योजनाः अग्रे अपि निरन्तररूपेण चलेयुः। एतत् अस्माकम् एव दायित्वं वर्तते। धन्यवादः। नमो नमः। धन्यवादः भगिन्यै। भवती बहु उत्तमरीत्या अतिलघुमाध्यमेन संस्थानस्य परिचयं, स्वागतम् आदि कृतवती। अतः पुनरेकवारं धन्यवादः। लक्ष्यमस्ति निश्चितं तथा विचारितम् आचरेम मित्र संस्कृतेन पाठनम् आचरेम मित्र संस्कृतेन पाठनम्। अस्मिन् एव क्रमे संस्कृतगीतार्थं संजीवनी गोरे रचयन्ती महोदयाम् आकारयामि। संजीवनी गोरे महोदया संस्कृत गीतं प्रस्तौतु। हरि ओं। सर्वेभ्यो नमो नमः।
स्वतन्त्रता दिवसस्य कृते सर्वेभ्यो बहवः शुभाशयाः। मम नाम सञ्जीवनी गोरे। अहं महाराष्ट्रराज्ये कोल्हापुरनगरे निवसामि। अहम् एकं देशभक्तिः गीतं गायामि। हरि ओम्। रचयन्ति काञ्चन शकुन्ता स्वं प्रतिशाखां यत्र कुलायं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं। रचयन्ति काञ्चन शकुन्ता स्वं प्रतिशाखां यत्र कुलायं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयम्। अपि सत्यमहिंसा धर्मास्पदं ददते प्रतिपदमेयं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं। जय भारति जय भारति जय भारति जय भारति। यमवनीसा ऋषिमुनिव्रजो मालां जपतीश्वर नाम्नः। हरि ओम हरि ओम हरि ओम हरि ओम। बालोऽस्ति मोहनः प्रत्येकं बालाराधाय ददाम्नः बालाराधाय ददाम्नः। सर्वादो कुरुते रविरावर्तं यत्रागतः स्वकीयं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं। गङ्गा यमुना प्रवहन्ति यत्र वै कृष्णा सह कावेरी या उत्तर दक्षिण पूर्व पश्चिमं पाययन्ति शुभवारी पाययन्ति शुभवारी। फलपुष्पमिदं क्वचित् प्रसुते तनुते केसरकायं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं। वैचित्र्यमयी धरणेरस्या पर्वाण्यपि विचित्रभासः क्वचित् प्रदीप्तिर्दीपावल्या होलीवर्णविलासः होलीवर्णविलासः। इह रागरङ्गयोर्हास्यमुदानां चतुर्दिशं प्राचुर्यं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं। यस्मिन् शिवालया मन्दिरमाला गगनं सम्भाषन्ते पुनः क्वचिदवा नगरे द्वारे तालं कोऽपि न दत्ते तालं कोऽपि न दत्ते। आयातः प्रेम्णो निनाद्य वेणुं ऊहे प्रभात सायं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं। रचयन्ति काञ्चन शकुन्ता स्वं प्रतिशाखां यत्र कुलायं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं। जय भारति जय भारति जय भारति जय भारति। जयतु संस्कृतं जयतु भारतं। धन्यवादः नमो नमः। धन्यवादः भगिन्ये। मम भारत देशो सोऽयं मम भारत देशो सोऽयं। धन्यवादः भगिन्ये। अस्मिन् एव क्रमे भारतस्योपरि भारतदेशस्योपरि भारतदेशस्य महत्त्वम् इति वाचनाय स्वातिधाय गुणे महोदयाम् आकारयामि। स्वातिधाय गुणे महोदया भारतस्य महत्त्वं प्रस्तौतु इति। वन्दे गुरूणां चरणारविन्दे सन्तर्शितस्वात्मसुखावबोधे जनस्य जाङ्गलिकायमाने संसारकालानमो शान्ते। सर्वेभ्यो नमो नमः। अहं सौ स्वातिधाय गुडे अस्मि। अहं महाराष्ट्रप्रान्ते पुणेनगरे निवसामि। सर्वेभ्यः 870तमस्य स्वातन्त्र्यदिनस्य हार्दाः शुभाशयाः। यस्मिन् देशे वयं जन्मधारणं कुर्मः
वयं सर्वे भाग्यवन्तः। अस्माकं जन्मभूमि भारतभूमि आदरणीयः पूजनीयः च भवति एव। देशवासिना गौरवं भवति। देशभक्तिः सर्वासु भक्तिषु श्रेष्ठा कथ्यते। अनया एव देशस्य स्वतन्त्रतायाः रक्षा भवति। अनया एव प्रेरिताः बहवः देशभक्ताः भगतसिंहः सुखदेवः च राजगुरु प्रभृतयः आत्मोत्सर्गम् अकुर्वन्। झाशीश्वरी राणी लक्ष्मीबाई, राणा प्रताप, मेवाड़ केसरी, शिवाजी राजा च प्रमुखाः देशभक्ताः अस्माकं देशे जाता। भारत माता अस्माकं जननी अस्ति, अतः भारत मातुः पूजा करणीया। अस्मासु देशभक्तिः सदा भवेत्। अस्माकं गृहस्य रक्षणं यथा प्रमुखं तथैव देशरक्षणम् अपि अस्माकं महत्त्वभूतं कार्यं। प्रथमं देशहितचिन्तनम्, अतः स्वहितचिन्तनम्। एवम् अस्माकं धारणा भवेत्। भारतदेशः सुजलां सुफलाम् अस्ति। काश्मीरतः कन्याकुमारी पर्यन्तं मम देशस्य अनेकाः भाषाः सन्ति। वेशभूषाः अपि भिन्ना भिन्ना अस्ति, किन्तु वयं सर्वे एकाः स्मः। पवित्राः नद्याः सन्ति, गंगा, यमुना, नर्मदा च, उत्तुंग, हिमालय पर्वतः अपि अस्ति। मम देशस्य संस्कृति सनातनः अस्ति। अस्माकं देशः निरन्तर वेदमन्त्रघोषः चलति। यथा मम देशः अस्ति तथा कोऽपि देशः नास्ति। मम देशः प्रतापशाली गौरवशाली अस्ति। यदि पुनः जन्म भवति तर्हि भारतदेशं योजनीय। जननी जन्मभूमिश्च स्वर्गादपि करियसि। जय हिंद, जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। धन्यवादः। बहु उत्तमरीत्या सुमधुरवाण्या भवती देशस्योपरि देशस्य महत्त्वम् उक्तवती, अतः पुनरेकवारं धन्यवादः। अस्मिन् एव क्रमे अहं वन्दे मातरम् इति व्याख्यानाय गीतार्थम् अहं ललित कुमार महोदयम् आकारयामि। ललित कुमार महोदयः। नमो नमः सर्वेभ्यः। मम नाम ललितः, अहं देहलीतः अस्मि। स्वतन्त्रता दिवसस्य अवसरे वन्दे मातरम् इति गायिष्यामि। वन्दे मातरम्, वन्दे मातरम्, सुजलां सुफलां मलयज शीतलां शस्य श्यामलां मातरम्। वन्दे मातरम्, वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी फुल्लकुसुमित द्रुमदलशोभिनी सुहासिनीं सुमधुरभाषिणीं सुखदां वरदां मातरम्। वन्दे मातरम्, वन्दे मातरम्, वन्दे मातरम्। जयतु भारतम्, जयतु संस्कृतम्। धन्यवाद। धन्यवादः महोदयः। अनुभव कथनाय अहं विजया गोखले महोदयाम् आह्वयामि। विजया गोखले महोदया। अस्तु, नास्ति वा? अग्रे सरोज यादव महोदयः। सरोज जी। जी जी महोदय।
हाँ स्वकीय अनुभवं प्रस्तौतु इति। अत्र उपस्थितेभ्यः सर्वेभ्यो नमो नमः। मम नाम सरोजा। अहं वडोदरानगरे निवसामि। सर्वप्रथमं सर्वेभ्यः स्वतन्त्रतादिवसस्य हार्दिक्यः शुभकामनाः। अहं भवद्भ्यः सर्वेभ्यः समक्षे एकं गीतं प्रस्तौमि, यस्य शीर्षकम् अस्ति शीतौ राजते भारत स्वर्णभूमि, अर्थात भारत देश इस धरती पर स्वर्ण भूमि के समान सुशोभित हो रहा है। सुकूडं सदैवास्ति खाद्यान्न भाण्डं नदीनां जलमयत्र पीयूषतुल्यम्। सुकूडं सदैवास्ति खाद्यान्न भाण्डं नदीनां जलमयत्र पीयूषतुल्यम्। इयं स्वर्णवद्भाति सश्रीधरेयं क्षितौ राजते भारत स्वर्णभूमि। क्षितौ राजते भारत स्वर्णभूमि। त्रिशूलाग्निनाभे पृथिव्यास्त्रघोरे अडूनां महाशक्तिविपूरितेयम्। त्रिशूलाग्निनाभे पृथिव्यास्त्रघोरे अडूनां महाशक्तिविपूरितेयम्। सदा राष्ट्ररक्षारतानां धरेयं क्षितौ राजते भारत स्वर्णभूमि। क्षितौ राजते भारत स्वर्णभूमि। भोग्या तथा कर्मसेव्या जगद्वन्दनीया च भूदेवगेया। इयं वीरभोग्या तथा कर्मसेव्या जगद्वन्दनीया च भूदेवगेया। सदा पर्वणानां उत्सवानां धरेयं क्षितौ राजते भारत स्वर्णभूमि। क्षितौ राजते भारत स्वर्णभूमि। इयं ज्ञानिनां चैव वैज्ञानिकानां विपश्चिज्जनानां इयं संस्कृतानाम्। इयं ज्ञानिनां चैव वैज्ञानिकानां विपश्चिज्जनानाम् इयं संस्कृतानां। बहूनां मतानां जनानां धरेयं क्षितौ राजते भारत स्वर्णभूमि। क्षितौ राजते भारत स्वर्णभूमि। इयं शिल्पिनां यन्त्रविद्याधराणां विचक्षणास्त्रीणां भूप्रबन्धे युतानाम्। इयं शिल्पिनां यन्त्रविद्याधराणां विचक्षणास्त्रीणां भूप्रबन्धे युतानाम्। नटानां नटीनां कवीनां धरेयं क्षितौ राजते भारत स्वर्णभूमि। क्षितौ राजते भारत स्वर्णभूमि। वने दिग्गजानां तथा केशरीणां तटीनाम् इयं वर्तते भूधराणाम्। वने दिग्गजानां तथा केसरीणां तटीनाम् इयं वर्तते खीनां शुकानां पिकानां धरेयं क्षितौ राजते भारत स्वर्णभूमि। क्षितौ राजते भारत स्वर्णभूमि। क्षितौ राजते भारत स्वर्णभूमि। धन्यवाद। जयतु भारतं जयतु संस्कृतं। धन्यवादः महोदयायै। यस्य वयं प्रतीक्षारताः स्मः सः समयः अस्माकं मध्ये आगतम्। ईश्वरौ गुरुरात्मेति मूर्तिभेदाद्विभागिने व्योमवद्व्याप्तदेहाय तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। अस्मिन् कार्यक्रमे महता सौभाग्येन समायाता संस्कृतविदुष्यः पूनम मालवीय महोदयाः अस्मन् मध्ये विराजमानाः सन्ति। एताः महोदयाः द एलिट आंग्ल विद्यालये वाराणस्यां संस्कृत प्राध्यापिका इति पदम् अलङ्कृताः।
ताः महोदयाः अहं प्रार्थयामि यत् अस्माकं मार्गं प्रशस्तीकर्तुम् उद्बोधनं महोदयाः। धन्यवादः। वागर्थाग्रसम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरः। सर्वेभ्यो नमो नमः। स्वतन्त्रता दिवसस्य हार्द्याः शुभकामनाः। कार्यक्रमः बहु शोभनं बहु सम्यक् आसीत्। मातृभाषाणां भवतु मल्हा, राष्ट्रभाषा भारतीयानां भवतु भाषा द्वेषनाशः, सर्वथा उद्घोषयामः भारतीयेषा अनुपमा सरसा चिरनवीना संस्कृता एषा गिर्वाणभाषा। अस्माकं संस्कृतभाषा गिर्वाणभाषा अस्ति। अस्माकं उत्तरप्रदेश राष्ट्रीय संस्कृत संस्थान माध्यमेन ऑनलाइन सरलतया पाठयति इति अस्माकं सौभाग्यमस्ति। अन्यथा 99 तमे वर्षे वयं महाविद्यालये विद्यालये शिबिर इत्यादि कृत्वा संस्कृतस्य ज्ञानं काठिन्यरूपेण प्राप्तवत्यः, किन्तु इदानीं सरलतया वयं गृहे भूत्वा संस्कृतस्य ज्ञानं प्राप्तुं कर्तुं शक्नुमः इति अस्माकं सौभाग्यस्य विषयः अस्ति। संस्कृतभाषा एका वैज्ञानिक भाषा अस्ति। वैज्ञानिक अनुसन्धानस्य आधारः अस्ति। सी.वी. रमन, प्रफुल्लचन्द्र राय, जगदीश चन्द्र बसु, डॉक्टर मेघनाथ साह, अब्दुल कलाम इत्यादि वैज्ञानिकाः संस्कृतस्य अनुरागी आसीत्। तस्य अनुसन्धानस्य आधारः अपि संस्कृतः एव आसीत्। अहं विद्यालये अस्मि। एक मेसेज अहं ददामि। अहं विद्यालये अस्मि। सांस्कृतिक कार्यक्रम चलति, बहु ध्वनिः आगच्छति, अतः अहं क्षम्यतामपि निवेदयामि। एकाकी स्थानम् अहं सर्च् कृतवती, किन्तु न प्राप्तवती। सर्वत्र ध्वनिः गूंजते, अतः अहं ध्वनि कृते क्षम्यतां निवेदयामि। जानति, एकवारं विद्वान् कपिल आसीत्, विद्वांसः आसीत्। सः जगदीश चन्द्र महोदयेन पृष्टवान्, भवान् वनस्पति मध्ये प्राण अस्ति इति कथम् अनुसन्धानं कृतवान्? तदा जगदीश चन्द्र बसु प्रश्नं पृच्छति कपिल महोदयेन कि भवान् वदतु, एक शब्द वदतु यस्मिन् मध्ये बहु वनस्पत्याः इण्डिकेट् भवेत्। शोर आगच्छति, क्षम्यताम्। तदा सः वदति शस्यश्यामला, शस्य शब्दं वदति। तदा जगदीश चन्द्र बसु वदति, पश्यतु, सः वैज्ञानिकः आसीत्, तथापि संस्कृतस्य महान् ज्ञानम् आसीत्। सः वदति, सस्य इत्युक्ते हत्या, शस्यश्यामला। यत्र हत्या कुत्र भवति? यत्र जीविनम् अस्ति तत्रैव हत्या भवति। अर्थात् वनस्पति मध्ये जीवनम् अस्ति। एतादृश अस्माकं भारतीय वैज्ञानिकाः अनुसन्धानस्य माध्यमं संस्कृतेव चयनं कृतवान्। अस्माकं गिर्वाणभाषा संस्कृतम्। अस्माकं भारतदेशस्य सौभाग्यं संस्कृतमेव अस्ति। अद्य स्वतन्त्रता दिवसः अस्ति। सांस्कृतिक कार्यक्रमस्य आयोजनं भव्यरूपेण अस्माकं विद्यालये अस्ति। तर्हि अहम् एकवारं पुनः निवेदनं करोमि, संस्कृतभाषा बहु महत्त्वपूर्ण अनिवार्या भाषा अस्माकं भारतदेशस्य अस्ति। साम्प्रतं वयं स्वतन्त्रः स्मः, किन्तु यदा परतन्त्रः आसन् तदा गुरुकुल संस्कृतस्य बहु बृहद्रूपेण विस्ताररूपेण अस्माकं भारतदेशे आसीत्। किन्तु मुगलशासः आङ्ग्लशासक आक्रमणं कृतवन्तः, अनन्तरं बहु हानिः जाता संस्कृतस्य। इदानीम् अनेकानि संस्थामाध्यमेन संस्कृतस्य प्रचारं चलति, तथापि आवश्यकता अस्ति अस्माकं संस्कृतस्य उत्थानस्य कृते। जानति, पुण्यपुरातनदेशोऽस्माकं मानवदर्शन शक्तिवतां प्रवहति पावन संस्कृतगङ्गा, किल्बिषजातं पादते सकल विश्व मंगल संरचने जुहूति सर्वोप्यात्मानम् आयुगमविरतमनुवर्तते इह राष्ट्र धर्म समुपासनम् वन्दे मातृभूम वन्दे वन्दे जगदम्बां वन्दे। एकवारम् अहं वदामि, संस्कृतं मे प्रियं। जानति, संस्कृतं मे प्रियं, भारतं मे प्रियं। संस्कृत अपि प्रियमस्ति, भारतमपि प्रियमस्ति। और एकवारम् अहं वदामि, संस्कृते चास्ति गीता
महाभारतं संस्कृते अस्ति रामस्य रामायणं संस्कृतं मे प्रियं भारतं मे प्रियं संस्कृते शिक्षणं संस्कृते भाषणं छात्रापि अत्र आगच्छन्ति संस्कृते चिन्तनमपि वयं कुर्मः संस्कृते गायनमपि वयं कुर्मः संस्कृते जीवनं किञ्चित् भूमो वयं संस्कृतं मे प्रियं जानाति यदि अस्माकं भारतदेशे संस्कृतभाषायाः विस्तारः बहु अधिकं भविष्यति चेत् अस्माकं नैतिकता उत्थानं भविष्यति अद्य एका मूल समस्या अस्ति अस्माकं छात्राणां मध्ये संस्कृतिः नास्ति सभ्यता नास्ति ज्येष्ठानां कृते सम्मानं नास्ति नैतिकपतनं भवति अधुना कारणम् अस्माकं मध्यतः एकः गीर्वाणभाषा गच्छति शनैः गच्छति अतः एतस्य संरक्षणं बहु आवश्यकम् अस्ति अतः निवेदनमस्ति उत्तर प्रदेश राष्ट्रीय संस्कृत संस्थानस्य एतद् व्यवस्था ऑनलाइन पाठ्यक्रमस्य बहु सम्यक् अस्ति शिक्षकैः दातव्यं यत् लिङ्कम् अस्ति तत् स्वीकृत्य ऑनलाइन शिक्षणं करणीयं कारणं सुरसु सुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना कवि कोकिल वाल्मीकि विरचिता रामायण रमणीय कथा अतीव सरला मधुर मंजुला नैव क्लिष्टा न च कठिना व्यास विरचिता गणेश लिखिता महाभारते पुण्य कथा कौरव पांडव संगर मथिता नैव क्लिष्टा न च कठिना कुरुक्षेत्र समरांगण गीता विश्व वंदिता भगवद गीता अमृत मधुरा कर्म दीपिका नैव क्लिष्टा न च कठिना कवि कुल गुरु नव रक्षोन्मेषजा ऋतु रघु कुमार कविता विक्रम शाकुंतल मालविका नैव क्लिष्टा न च कठिना सुरस सुबोधा विश्व मनोज्ञा ललिता विद्या रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना यदि वयम् अस्माकं भारतदेशस्य संस्कृतिः भाषा याः पुनरुत्थानं कुर्मः तदा अस्माकं भारतस्य विकासः स्वयमेव भविष्यति यत् आधुनिक समस्या अस्ति बालकस्य संस्कार उत्थानं तत् स्वयमेव भविष्यति मोरल एजुकेशन स्वयमेव अग्रे भविष्यति यदि वयं संस्कृतं पठामः भारतदेशस्य यदि सेवा कर्तुम् इच्छति चेत् भारतदेशस्य गीर्वाणभाषायाः अपि संरक्षणं करणीयम् अस्तु वदतु संस्कृतं जयतु भारतं धन्यवादः सर्वेभ्यः नमो नमः एकवारं पुनः धन्यवादः कार्यक्रमः बहु सुन्दरम् आसीत् या कार्यक्रमः प्रस्तुत कृतवन्तः बहु सम्यक् समीचीना आसीत् पुनः अहं धन्यवादः निवेदयामि अस्तु नमो नमः जी नमस्ते धन्यवादाः महोदयायै धन्यवाद ज्ञापनं कर्तुं समन्वयकः धीरज मैथाणी महोदयां निवेदयामि महोदयाः धन्यवादं ज्ञापयन्तु इति आदरणीयाः धीरज मैथाणी महोदयाय ॐ पावकान सरस्वती वाजे निर्मजुलते यज्ञं वष्टदेवसो ॐ वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यमनत्वा कृतकृत्यास्युस्तं नमामि गजाननम् ॐ आ ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि जायताम राष्ट्रे राजन्यः सूरैकवियो दिवादि महारथो जायतान्धो निर्देमुखोढाटड्वाना सुशक्तिः पुरन्द्रयो कार्ष्णो रथेष्ठाः सभेयो जुवास्य जजमानस्य वीरो
जायता निकामे निकामेनः प्रतिनयो आविर्भादो फालावतो न ओकदयः योगक्षेमो नः कल्पतां माम्। इदं वैदिकं मङ्गलाचरणम् उक्त्वा वयं सर्वे अपि एतं कार्यक्रमम् इतोपि समृद्धं कुर्याम। अद्य उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन संस्कृत सप्ताहम् उद्दिश्य अथ च स्वतन्त्रता दिवसम् आलक्ष्य समायोजितेऽस्मिन् आभासिके प्रेरणा सत्रे आभासिकं प्रेरणा सत्रं तत्र समायोजितं। तो अद्यतने अस्माकं राष्ट्रपतेः भाषणं देशवासिभ्यः तत्र महोदया उदीरितं। तो स्वतन्त्रता नाम स्वस्मिन् तन्त्रे यदा वयं स्वकीयं यत् तन्त्रं भवति या व्यवस्था भवति ये आदर्शाः भवन्ति तदनुगुणम् आचरणं कुर्मः चेत् तत् स्वतन्त्रतं स्वतन्त्रता भावः स्वातन्त्र्यं तत्र कथ्यते। तो भारतं स्व इति शब्दस्य तात्पर्य गृह्यते यत् स्वस्य संस्कृति स्वस्य सभ्यता स्वस्य भाषा स्वकीयं स्वाभिमानं स्वकीयं स्वरूपम् एतत् सर्वं यदा विचार्यते समग्रतया तदा यद् आदर्शभूतं स्वरूपं समक्षम् आयाति तेनेव स्वातन्त्र्यम् इत्यस्य अर्थः पूर्णः भवति। तो 870तमः स्वतन्त्रता दिवसः अस्माभिः अद्य समाचर्यते। स्वाधीनता दिवसस्य अवसरे तत्र धूयमानः अस्माकं त्रिवर्णध्वजः भवतु सा रक्तप्राचीरतः लालकिलातः अथ च राज्यानां राजधानीषु अस्माकं समीपे अस्माकं गृहे अस्माकं परिसरे अस्माकं हृदये एव सा धूयमाना ध्वजः अस्माकं हृदये उत्साहं महदुत्साहं जनयति। एषः उत्सवः अस्माकं 40 कोटि परिमित संख्यकेभ्यः देशवासिभ्यः तत्र अस्य दिनस्य महत्त्वं जनयति। यथा स्वपरिवारेण सह विभिन्नाः उत्सवाः अस्माभिः समाचर्यन्ते तथैव वयं स्वतन्त्रता दिवसं गणतन्त्र दिवसं वा परिवारेण सह सदैव समाचरेम। यस्य सदस्याः भवन्ति अस्माकं सर्वेपि देशवासिनः। 15 अगस्त इत्येतद् दिनं देशे विदेशे सर्वेपि भारतीयाः ध्वजारोहण समारोहे भागं गृह्णन्ति। तो तदेव तामेव प्रासंगिकतां समुद्दिश्य अस्माकं ये संस्कृत शिक्षणे कृते भूरि परिश्रमाः
कटिबद्धतया संस्कृत समाराधन तत्पराः शिक्षकाः सन्ति। तत्र श्रीमती अनीता पांडे महोदया, श्रीमती अनीता वर्म महोदया, श्रीमान लक्ष्मीकांत पाठक, श्री विष्णुकुमार पाठक, महेंद्र मिश्रश्च एते हि अद्यतन दिवसस्य प्रासंगिकताम् उद्दिश्य सत्रमिदं समायोजितम्। अस्माकम् अत्यन्तं सौभाग्यं यत् अस्मिन् सत्रे दि एलिट आंग विद्यालय वाराणसीतः वक्तृत्वरूपेण श्रीमती पूनम मालवीया महोदया या संस्कृत विषयान् छात्रेभ्यः अत्यन्तं सुगमतया पाठयति। सा महोदया अत्र समागत्य अस्माकं स्वतन्त्रता दिनस्य महत्त्वं, संस्कृतस्य महत्त्वं, अथ च वयं कथं संस्कृतं स्वाभिमानं मत्वा पठेम, पाठयेम, तस्य प्रचारं कुर्मः, एतत् सर्वमपि अत्यन्त संक्षेपेण बोधितवती। यद्यपि महोदयाः अद्यतनदिने बहुषु कार्येषु व्यापृतायां सत्यामपि अस्माकं कृते समयं कल्पितवती। तदर्थं वयम् अस्य प्रेरणासत्रस्य प्रेरिकारूपेण समागतवत्यै दि एलिट आंग विद्यालय वाराणस्याः संस्कृत प्राध्यापिकायै श्रीमत्यै पूनम मालविका महोदयायै संस्थानप्रतया समस्त शिक्षकाणां प्रतया समुपस्थितानां शिक्षार्थिनां प्रतया च धन्यताम् आविष्कृत्य आत्मानं धन्यं मन्यामहे। अथ च अस्य सत्रस्य ये मार्गदर्शकाः भवन्ति, अस्माकं निर्देशकाः श्रीमन्ता विनय श्रीवास्तव महोदयाः, येषां मार्गदर्शने संस्थानं समग्रे प्रदेशे न अपि समग्रे देशे अथ च विदेशे अपि ऑनलाइन भाषा शिक्षण कक्षाणां माध्यमेन संस्कृतं पाठयत् प्रचारयत् च वर्तते। तेभ्यो मार्गदर्शकेभ्यो निदेशकवर्येभ्योऽपि सादरं धन्यताम् आविष्करोमि। अथ च ये पूनम मालविका महोदयाया इव अस्माकं एतेषु प्रेरणासत्रेषु आगत्य स्वीयेन उद्बोधनेन शिक्षार्थिनां मार्गदर्शनं कुर्वन्ति, संस्कृतपठनस्य लाभान् बोधयन्ति, संस्कृत पठितुं प्रेरयन्ति। तादृश अस्माकं ये प्रेरणादायकाः सन्ति तेभ्यः प्रत्यक्ष परोक्ष रूपेण सहयोगिभ्यः, अस्य सत्रस्य समायोजकेभ्यः, निवेदक प्रशिक्षकेभ्यः, समन्वयक गणप्रतया अत्र समुपस्थितेभ्यः, अथ च अस्माकं कार्यालयप्रतया ये प्रत्यक्ष परोक्ष रूपेण सत्रेऽस्मिन् सम्पृक्ताः भवन्ति, सत्रस्य निमित्तम् अस्माकं मार्गदर्शनं कुर्वन्ति, तेभ्यः धन्यतां तावत् अहं सविनयम् आविष्करोमि। मंगलाचरणम् आरभ्य शान्तिमन्त्रं यावत् ये शिक्षार्थिनः अत्र सहभागितां गृह्णन्ति कार्यक्रमेषु, ते अन्यान् अपि प्रेरयन्ति, पुनः स्वकीयमपि तत्र आत्मविश्वासम् आत्मोत्कर्षं वर्धयन्ति। अग्रे एतादृशा एव शिक्षार्थिनः द्वित्रान् न अपि तु 10-15 जनान् संस्कृतम् अध्येतुं प्रेरयन्ति। तेभ्योऽपि अहं धन्यवादं वितनोमि। अथ च समग्रस्यापि सत्रस्य चिन्तकेभ्यः
ये केभ्यः अस्माभिः सह सम्पृक्तः सम्बद्धः च भवन्ति तेभ्यः सर्वेभ्योऽपि अहं कोटिशः धन्यवादं वितीर्य एकं तत्र अन्ते वाक्यं वदामि। अस्य समग्रस्यापि प्रपञ्चस्य किम् उद्देश्यम् इति यदा वयं विचारयामः चेत् तदा एकमेव उत्तरम् आयाति यत् इयं कक्षा सर्वकारपरतया निःशुल्करूपेण प्रचलति। वयं सर्वकारस्य औदार्येण संस्कृतं सदृशम् अत्यन्तं दुर्लभं शिक्षणम् अत्यन्तं सहजतया अत्यन्तं सुलभतया अत्यन्तं सरलतया च समर्जितवन्तः संस्कृतं पठितवन्तः। अतः अस्माकं समेषामपि संस्कृतशिक्षार्थिनाम् एकं दायित्वं नैसर्गिकरूपेण भवति यत् वयम् अन्यान् अपि संस्कृतम् अध्येतुं प्रेरयेम। तदा एव वयम् अस्मात् ऋणात् ऋणी भवितुं शक्नुमः। यदा कदापि जीवने मानव जीवने यत्किमपि निःशुल्करूपेण प्राप्यते तस्य शुल्कं वयं नूनमेव दद्मः। येन केन प्रकारेण अस्माकं परतया येन केन साधनेन वयं तस्मात् अनुबन्धात् आत्मानं मोचयितुं शक्नुमः तत् सर्वमपि अस्माभिः चिन्तनीयम्। वयं ये केऽपि अधुना अत्र स्मः अस्माभिः अद्य स्वतन्त्रता दिवसे स्वकीयं स्वाभिमानं वर्धयितुं स्वकीयं स्वरूपं ज्ञातुं एकं तत्र पद्यमस्ति जानाति विविधा भाषा जानाति विविधा कला आत्मानं स न जानाति यो न जानाति संस्कृतम्। आत्मानं ज्ञातुम् आत्मनो स्वरूपं ज्ञातुम् आत्मानो वास्तविकं यद् शास्त्रनिर्दिष्टं स्वरूपमस्ति यद् अस्माकं स्वाभिमानम् अस्ति तस्य पुनरुज्जागरणे अस्माकं नूनमेव संस्कृतम् अध्येतव्यम्। संस्कृतम् अधीत्य वयं कैः सह संवादं करिष्यामः कैः सह केन माध्यमेन व्यवहारं करिष्यामः कथम् अस्माकं सर्वकारः इतोपि औदार्येण संस्कृतं पठितुं साधनानां सृष्टिं कुर्यात् तदर्थम् अस्माभिः संस्कृतपठेतॄणां संस्कृतम् अध्येतॄणां संस्कृतसमुपासकानां संस्कृतं स्वाभिमानं ये मन्वते तादृशानां संख्या वर्धनीया। तदर्थम् अद्य वयम् अस्मिन् स्वतन्त्रता दिवसे एकं संकल्पं स्वीकुर्मः यत् अहं स्वकीये परिवारे स्वकीये समाजे स्वकीयायां वसत्यां यत्र अहं गच्छामि यस्मिन् विद्यालये पठामि यस्मिन् महाविद्यालये पठामि यस्मिन् विश्वविद्यालये पठामि यस्मिन् प्रतिष्ठाने पठामि यस्मिन् संस्थाने पठामि यस्मिन् कार्यालये गच्छामि तत्र अहं द्वित्रान् जनान् नूनमेव संस्कृतम् अध्येतुं प्रेरयेयम्। यदा वयम् एतत् सर्वं करिष्यामः तदा अस्माकम् एतत् स्वतन्त्रता दिनं स्वातन्त्र्य दिवसः सफलः साकारी च भविष्यति। साकारी सफलः किं तत्र अस्माकम् एतत् दिनं सार्थकं भविष्यति। सार्थकं नाम अर्थेन सहितं सार्थकं प्रयोजनेन सहितं यद् भवति स्वकीयं तत्र यद् अस्माभिः एतद् अयं पुरुषार्थः समाचरितः संस्कृत अध्ययनस्य तं पुरुषार्थम् इतोपि सार्थकं कर्तुं वयम् अन्यान् अपि प्रेरयामः। तदेव उक्त्वा अहं पुनः 8-सप्ततितमस्य स्वतन्त्रता दिवसस्य शुभकामनाः भवद्भ्यः प्रयच्छन् तावत् विरमामि। यद्यपि अस्मिन् उपक्रमे अहं
पूर्वतः आदिष्टनासं तथापि अत्र सहजतया सरलतया च सविनयं सत्र निवेदकाः प्रशिक्षकाः उक्तवन्तः यत् धन्यवादः भवत्परतया ज्ञापिता भवेत्। तो तदर्थम् समागतः भवद्भ्यः पुनः अस्य दिनस्य हार्दिक शुभकामना वितीरन् तावत् विरमामि। जयतु संस्कृतं जयतु भारतं वन्दे सदा स्वदेशम् एतादृशं स्वदेशम्। यतो हि समन्वयकः धीरज मैथानी महोदयस्य स्वास्थ्यं समीचीनं नास्ति, मुखात् प्रतिभाति, तथापि अस्माकं निवेदनं सः स्वीकृत्य धन्यवादज्ञापनं कृतवन्तः। तस्य कृते मम पक्षतः मम शिक्षक पक्षतः धन्यवाद। धन्यवादः। ये सर्वेषां कृते धन्यवादं दत्तवन्तः तेभ्यः धन्यवादः। अस्माकं पार्श्वे तु शब्दः नास्ति, तथापि सर्वेषां पक्षतः आशीर्वाद स्वीकर्तुम् अहं धन्यवादं वितनोमि। अग्रे कार्यक्रमस्य अन्तिमचरणः चलति। कार्यक्रमस्य अंतिम चरणे शांति मंत्रार्थम अहम अनीता पांडे महोदयाम् आह्वयामि। अनीता पांडे महोदया, भवती शांति मंत्रेण कार्यक्रमस्य समापनं कारयतु इति। धन्यवाद महोदय। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरुवे नमः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृति वाणी, सदने सदने जन जन वदने जयतु प्रियं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा, कल कल छल छल प्रहोत दिशि दिशि पावन संस्कृति धारा। छल कल कल छल छल प्रहोत दिशि दिशि पावन संस्कृति धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा दुःखभाग् भवेत्। ओम शांति शांति शांति। नमो नमः। पुनर्मिलामः।